ॐ तत्सत्। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराणं तृतीयः स्कन्दः अथ प्रथमोऽध्यायः। श्रीशुक उवाच एवमेतत्पुरा पृष्टो मैत्रेयो भगवान् किल छत्रावनं प्रविष्टेन त्यक्त्वा स्वगृहमृद्धिमत् यद्वा अयं मन्त्रकृद्वो भगवान् अखिलेश्वरः पौरवेन्द्रगृहं हित्वा प्रविवेशात्मसात्कृतं राजोवाच कुत्र छत्तुर्भगवता मैत्रेयेनाससङ्गमः कदा वा सह संवाद एतद्वर्णय नः प्रभो न ह्यल्पार्थोदयस्तस्य विदुरस्यामलात्मनः तस्मिन् वरीयसि प्रश्नः साधुवादोपबृंहितः सूत उवाच स एव मृषिवर्योऽयं पृष्टो राज्ञा परीक्षिता प्रत्याहतं सुबहु विप्रीतात्मा श्रूयतामिति। श्रीशुक उवाच यदा तु राजा ससुतान् साधून् पुष्णन्न धर्मेण विनष्टदृष्टिः भ्रातुर्यविष्ठस्य सुतान् विबन्धून् प्रवेश्य लाक्षा भवने ददाह यदा सभायां कुरु देवदेव्याः केशाभिमर्शं सुतकर्मगह्यं न वारयामास नृपः स्नुषायाः स्वाश्रैर्हरन्त्याः कुचकुङ्कुमानि द्यूते त्वधर्मेण चितस्य साधो सत्यावलम्बस्य वनागतस्य न याचतो दात्समयेन दायं तमोजुषा नो यदजातशत्रोः यदा च पार्थ प्रहितः सभायां जगद्गुरुर्यानि जगाद कृष्णः नातानि पुंसाममृतायनानि राजोरुमेने क्षतपुण्यलेशः यदोपहूतो भवनं प्रविष्टो मन्त्राय पृष्टः किल पूर्वजेन अथाह तन्मन्त्रदृशां वरीयान् यन्मन्त्रिणो वैदुरिकं वदन्ति अजातशत्रोः प्रतियच्छदायं तितिक्षतो दुर्विसहं तवागः सहानुजो यत्र वृकोदराहि स्वसनृषा यत्त्वमलं बिभेषि पार्थांस्तु देवो भगवान् मुकुन्दो गृहीतवान् सच्चितिदेवदेवः आस्ते स्वपुर्यां यदुदेवदेवो विनिर्जिता शेष नृदेवदेवः स एष दोषः पुरुषद्विडास्ते गृहान् प्रविष्टो यमपत्यमत्या पुष्णासि कृष्णाद् विमुखो गतश्रीस्त्यजास्वसैवं कुलकौशलाय इत्यूचिवांस्तत्र सुयोधनेन प्रवृद्धकोपस्फुरिताधरेण असत्कृतः सत्स्पृहणीयशीलः छत्ता सकर्णानुजसौबलेन क एनमत्रोपजुहाव जिह्मं दास्याः सुतं यद्बलिनैव पुष्टः तस्मिन् प्रतीपः परकृत्य आस्ते निर्वास्यतामासु पुराच्छ्वसानः स इत्थमत्युल्बणकर्णबाणैर्भ्रातुः पुरो मर्मसुताडितोऽपि स्वयं धनुर्द्वारि निधाय मायां गतव्यथो यादुरुमानयानः स निर्गतः कौरवपुण्यलब्धो गजाह्वयात्तीर्थपदः पदानि अन्वाक्रमत्पुण्यचिकीर्षयोर्व्यां स्वाधिष्ठितो यानि सहस्रमूर्तिः पुरेषु पुण्योपवनाद्रिकुञ्जे स्वपङ्कतो येषु सरित्सरःषु अनन्तलिङ्गैः समलङ्कृतेषु चचार तीर्थायतनेष्वनन्यः गाङ्पर्यटन्मेध्यविविक्तवृत्तिः सदा प्लुतोऽधः शयनोऽवधूतः अलक्षितः स्वैरवधूतवेषो व्रतानि चेरे हरितोषणानि इत्थं व्रजन् भारतमेव वर्षं कालेन यावद्गतवान् प्रभासं तावच्छसास क्षितिमेकचक्रा मेकातपत्रामजितेन पार्थः तत्राथ शुश्रावसुहृद्विनष्टिं वनं यथा वेणुजवह्नि संश्रयं संस्पर्धया दग्धमथानुशोचन्
सरस्वतीं प्रत्यगियाय तूष्णीं तस्यां त्रितस्योऽसनसो मनोश्च पृथोरथाग्नेरसितस्य वायोः तीर्थं सुदासस्य गवाङ्गुहस्य यच्छ्राद्धदेवस्य स आशिसेवे अन्यानि चेह द्विजदेवदेवैः कृतानि नानायतनानि विष्णोः प्रत्यङ्गमुख्याङ्कितं मन्दिराणि यद्दर्शनात् कृष्णमनुस्मरन्ते ततस्त्वतिव्रज्य सुराष्ट्रमिद्धं सौवीरमत्स्यान् कुरुजाङ्गलांश्च कालेन तावद्यमुनामुपेत्य तत्रोद्धवं भागवतं ददर्श स वासुदेवानुचरं प्रशान्तं बृहस्पतिः प्राक्तनयं प्रतीतम् आलिङ्ग्य गाढं प्रणयेन भद्रं स्वानामपृच्छद् भगवत्प्रजानां कच्चित् पुराणौ पुरुषौ स्वनाभ्य पाद्मानुवृत्त्येह किलावतीर्णौ आसात उर्व्याः कुशलं विधाय कृतक्षणौ कुशलं सूरगेः कच्चित् कुरोनां परमः सुहृन्नो भामः स आस्ते सुखमङ्गसौरिः यो वै स्वश्रीणां पितृवद्ददाति वरान् वदान्यो वरतर्पणेन कच्चिद्वरोधाधिपतिर्यदूनां प्रद्युम्न आस्ते सुखमङ्गवीरः यं रुक्मिणी भगवतोऽभिलेभे आराध्य विप्रान् स्मरमादिशर्गे कच्चित् सुखं सात्वत वृष्णिभोज दासार्हकानामधिपः स आस्ते यमभ्यसिञ्चच्छतपत्रनेत्रो नृपाशनासां परिहृत्य दूरात् कच्चिद्धरे सौम्यसुतः सदृक्ष आस्ते ग्रनीरथिनां साधुशाम्बः अशोतयं जाम्बवती व्रताढ्या देवं गुहं योऽम्बिकया धृतोऽग्रे क्षेमं स कच्चिद्युयुधान आस्ते यः फाल्गुनाल्लब्धधनुरहस्यः लेभेञ्जसाधोक्षज सेवयैव गतिं तदीयां यतिभिर्दुरापां कच्चिद्बुधः स्वस्त्यनमीव आस्ते स्वफल्कपुत्रो भगवत्प्रपन्नः यः कृष्णपादाङ्कितमार्गपांसो स्वचेष्टता प्रेम विभिन्नधैर्यः कच्चिच्छिवं देवकभोजपुत्र्या विष्णुप्रजाया इव देवमातुः या वै स्वगर्भेण दधार देवं त्रयी यथा यज्ञवितानमर्थम् अपिष्विदास्ते भगवान् सुखं वो यः सात्वतां कामदुघो निरुद्धः यमामनन्ति स्म शब्दयोनिं मनोमयं सत्त्वतुरीयतत्त्वम् अपिष्विदन्ये च निजात्मदैव मनन्यवृत्त्या समनुव्रता ये हृदिकसत्यात्मज चारुदेष्णा गदादयः स्वस्ति चरन्ति सौम्य अपि स्वदौर्भ्यां विजयाच्युताभ्यां धर्मेण धर्मः परिपाति सेतुं दुर्योधनो तप्यत यत्सभायां साम्राज्यलक्ष्म्या विजयानुवृत्त्या किन्वा कृताघे स्वघमत्यमर्षि भीमो हि वद्दीर्घतमं व्यमुञ्चत् यस्याङ्घ्रिपातं रणभूर्नसेः मार्गं गदायाश्चरतो विचित्रम् कच्चिद्यशोधारथयूथपानां गाण्डीवधन्वोपरतारिरास्ते अलक्षितो यच्छरकूटगूढो मायाकिरातो गिरिशस्तुतोष यमावुतश्वित्तनयौ पृथायाः पार्थैर्वृतौ पक्ष्मभिरक्षिणीव रेमात उद्दाय मृधे स्वरिक्थं परात् सुपर्णाविव वज्रिवक्त्रात् अहो पृथापि ध्रियतेर्भकार्थे राजर्षिवर्येण विनापितेन यस्त्वेकवीरोधिरथो विजिज्ञे धनुर्द्वितीयः ककुभश्चतस्रः सौम्यानुशोचेतमधः पतन्तं भ्रात्रे परेताय विदुद्रुहेयः निर्यापितो येन सुहृत् स्वपुर्या अहं स्वपुत्रान् समनुव्रतेन सोऽहं हरेर्मर्त्य विडम्बनेन दृशो नृणां चालयतो विधातुः नान्योपलक्ष्यः पदवीं प्रसादात्
चरामि पश्यन् गतविस्मयोऽत्र नूनं नृपाणां त्रिमदोत्पथानां महीं मुहुश्चालयतां च मूभिः वधात् प्रपन्नार्तिजिहीर्षयेषो प्युपैक्षताघं भगवान् कुरूणाम् अजस्य जन्मोत्पथनाशनाय कर्माण्यकर्तुर्ग्रहणाय पुंसां नन्वन्यथा कोर्हति देहयोगं परो गुणानामुत कर्मतन्त्रम् तस्य प्रपन्नाखिललोकपानामवस्थितानामनुशासने स्वे अर्थाय जातस्य यदुस्वजस्य वार्तां सखे कीर्तयतीर्थकीर्तेः। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुरोद्धव संवादे प्रथमोत्सवः। श्रीकृष्णार्पणमस्तु।